त्रिदलम् त्रिगुणाकारम् त्रिनेत्रम् च त्रियायुधम् त्रिजन्म पापसंहारम् एकबिल्वम् शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजाम् करिष्यामि एकबिल्वम् शिवार्पणम् कोटिकन्या महादानम् तिलपर्वतकोटयः काञ्चनम् शीलदानेन एकबिल्वम् शिवार्पणम् काशीक्षेत्रनिवासम् च कालभैरव प्रयागे माधवम् दृष्ट्वा एकबिल्वम् शिवार्पणम् इन्दुवारे व्रतम् स्थित्वा निराहारो महेश्वर नक्तम् हौष्यामि देवेश एकबिल्वम् शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिक कृतम् तथा तटाकादि च सन्तानम् एकबिल्वम् शिवार्पणम् अखण्डबिल्वपत्रम् च आयुतम् शिवपूजनम् कृतम् नाम सहस्रेण एकबिल्वम् शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वम् शिवार्पणम् सालग्रामेषु विप्राणाम् तटाकम् दशकूपयो यज्ञकोटिसहस्रश्च एकबिल्वम् शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकबिल्वम् शिवार्पणम् बिल्वानाम् दर्शनम् पुण्यम् स्पर्शनम् पापनाशनम् अघोर पापसंहारम् एकबिल्वम् शिवार्पणम् सहस्रवेद पाठेषु ब्रह्मस्थापनमुच्यते अनेक एकबिल्वम् शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनम् तथा अनेकजन्मपानि एकबिल्वम् शिवार्पणम् बिल्वाष्टकमिदम् पुण्यम् यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वम् शिवार्पणम्